शुभतिथ्यायां श्रवण नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण शुभ मुहूर्ते मंगल विशेषण विशिष्टायां अस्यां शुभतिथौ अस्य देवदेवस्य श्रीमृकलाण्डकोटि ब्रह्माण्डनायकस्य श्रेयपदे पुरुषोत्तमस्य अगणितानेव दिव्यावतारकस्य अस्मिन् क्षेत्र निवास रसिकस्य श्री लक्ष्मी पद्मावती समेत कल्याण वेंकटेश्वर स्वामिनः प्रीत्यर्थं नवान्निक प्रयध्वर ब्रह्मोत्सवे ज्ञानार्धं वा संभवत्यपि सर्वदोष समनार्थं संपूर्ण ब्रह्मोत्सव पुण्यफलावाप्यर्थम् एकान्निक प्रयध्वर पुष्पयाग महोत्सवाख्ये कर्मणि श्री लक्ष्मी पद्मावती समेत कल्याण वेंकटेश्वर स्वामिनः पुष्पयाग महोत्सवांग पुष्पे अधिदेवता क्वानाधि आराधनांगभूत ततः पूर्वे मंडपसुत्यर्थं वस्तुसुत्यर्थं स्थलसुत्यर्थं द्रव्यसुत्यर्थं सर्वोपकरणसुत्यर्थं स्वस्ति पुण्याः वाचनांग निर्विघ्नेन परिसमावाप्यर्थं विश्वक्सेनाराधनांग कुंभपूजां करिष्ये। ओम धारा सदप्तशतमानशेषरसरत्सपरिपूरतेषु अभिगृह्णन् प्रतिपादयित्ते गुणामि रत्ताकं सुचरकं सुशर्म शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पोता पोततमा पुण्या पुण्यतमा मेध्वा मेद्धतमा मृता मृतरसाः ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं मन्यं पावनं सर्वकारणं पादोद्भवं शुद्धं सर्वमङ्गलदायिन ब्रह्मणा समृतं गच्छामन्त्रबोधं शुभावः तुङ्गभद्रा च कृष्णवेणी च गौतमी विख्याता पञ्चगङ्गा प्रकीर्तिताः तत्कर्म विघातिनः समर्पयामि कुम्भेऽस्मिन् साफल्यं गुरुकर्मसु राजसमुद्भूता सकाय पल्लवत्वचः पुष्पान् कुम्भे तर्पयामि सर्वदोषापनत्तये कैल समुद्भूता त्रिनेत्रहर सम्मत सुखयादरतं सर्वं पापं वीराञ्चमेन रत्नानि दाशुषे सुवातु सवितापकः सम्भागं चित्रवीमहे पाञ्चभौतिकमावाहयामि सर्वतीर्थजलमावाहयामि तेभ्यो इन्द्रस्वविश्वे देवा मुञ्जन्तु भरतस्वस्याम् वरुणमावाहयामि रक्ताम्बरमावाहयामि वरुणाय नमः इदमासनो वरुणाय नमः पाद्यं समर्पयामि आचमनीयं समर्पयामि एते स्नानप्लोतवस्त्राभरणीलार्थान् पुण्यपुष्पाक्षुदानीं समर्पयामि वरुणाय नमः दिव्यश्रीचन्दनं समर्पयामि वरुणाय नमः धूपमाग्रापयामि वरुणाय नमः दीपं दर्शयामि वरुणाय नमः फलोपहारं निवेदयामि पानीयाचमनं समर्पयामि सदक्षिणाकां ताम्बूलं समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि वरुणाय नमः सर्वोपचारान् समर्पयामि ओम ददानो पद्माकार मंडले विश्वक्षे नमः आयातु भगवान् दिव्यो दान्तस्यान्तो जनप्रियः सर्वभक्तानां सर्वदा जनतोपरः सूत्रवतीयासाः योजपरं धा देवतावृणमन्यस्तधर्मधानित्यवृवस्सारकामिनं शान्तं भगवन्तं वो शान्तमावाहयामि अमितमावाहयामि नित्यानपाकनमावाहयामि वामे जगामावाहयामि विश्वक्सेनाय नमः लं हं यं रं वं मञ्चोपचारमन्त्रे पुष्पेणासनमरिकल्पयामि यामे शस्तान् धनदान दातो प्रणामो समर्पयामि प्रार्थनान् समर्पयामि औपचारिकस्नानो समर्पयामि ओम सोम अप्सरस्य गन्धो गन्धर्वेश जगत्तिषः दिव्यश्रीचन्दनं समर्पयामि दक्षविदर्वरेण्यं भर्गो देवस्य धीमहि ओम विश्वक्सेनाय नमः ओम हराय नमः ओम नित्यानपागिने नमः ओम जगागे नमः अग्निन्दोतं वृणीमहे होतारं विश्ववेदस अहमस्मि प्रथमचारुतस्य ददातु सखदेवमावाह फलोपहारं निवेदयामि पानीयं समर्पयामि सदक्षिणाकदाम्बूलं समर्पयामि
सुरासरसरोरत्नमरेश खचिताङ्घ्रगी सूर्याय विश्वप्रीणाय ते नमः विश्वक्सेनरेर्भक्तभोजागाम्हे नमः भगत श्रीदोत्पादो प्रणामं कारयेत् तदा अनयाज्ञानावाहन त्रयोदशोपचार पूजा भगवान् विश्वक्सेनः सुप्रसन्नः सुप्रीतो वरदो भवतु पुरनुज्ञानः पुण्यं सुपुण्याहं वाचयिष्ये वाचताम् पुण्याहं करोमि पुरुष्वा सप्राक्षितम् अस्तु प्रजापतिप्रियदा प्रियतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि तो देवा अवन्तु नो यतो विष्णुर्विजक्रमे पृथिव्याः सप्तधामभिः विष्णुर्विजक्रमे त्रयधा निदते समोढवस्य भागोऽसुरे पदा विजक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् कर्माणि पश्यदयता भृतानि पस्पसे इन्द्रस्य गच्छसखा विष्णो परमं पदकं सदा पश्यन्ति सूरया दिवीव चक्षुराततो प्रासो विपञ्जभोजग्रवाकं सस्समिन्धते विष्णोर्यत्परमं पदम् द्रविणोदाद्रविणसस्तुरस्य द्रविणोदासनरस्य प्रियं सते द्रविणोदा वीरवते मिषन्न द्रविणोदारासते दीर्घमायुः सविता पुरस्तात्सवितोत्तरात् सविता धरात् सवितानस्वद सर्वदा आदिं सवितानो रासतां दीर्घमायुः नवा भवति जायमानोऽह्नाकेतुषसां मेत्यग्रे आगं देवेभ्यो विदधात्यागन् प्रचन्द्रमा सरद दीर्घमायुः जन्नया पतं ते तविद्योर्फलं ते मे अप्याकाम्या जनिष्ठो अपनरगस्वजात प्रोर्वशी सरद दीर्घमायुः सञ्जीव सरदा वर्धमानसंहे मन्तान् शतमवसन्ता शतमिन्द्राग्ने सविता बृहस्पतिः सदायजा विधेममुनर्तुः देवा वसवः सौम्या सत्यदस्रो देवीर्जरा स्रविष्ठो हिरण्यम्बान्तरः परस्तात् संवत्सरेण ममृतः स्वस्ति हिरण्यरूपस्य हिरण्यसन्तृगवान्नपात्सेद हिरण्यवर्णा हिरण्यया प्रयाणेन सत्या दुरण्यदातद्यन्नमस्मै अध्यामस्तोमो असनयामवाजमानो मन्त्रं सरदे होपयाच शरणभक्तमदवशन्तरा भूतां स्वाश्विनो कामप्राह क्षन्त्वा विधन्त्वा पुनरागा पुनर्नव सर्वाङ्गः सर्वं तेजक्षः सर्वमागश्च देविदम् यमनं बृहस्पतिमिन्द्रं दानाय चोदय वाचं विष्णुवं सरस्वतीवं सवितारं च वादिनो मकं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुवं सूर्यं ब्रह्माणं च बृहस्पतिम् वरुणा सौमनसमदृप्तं रायस्पोषं यजमानेषु धत्तं प्रजां पुष्टिम्भूतिमस्मासु धत्तं दीर्घायुत्वाय प्रदरतन्न आयुः जातश्रिय आनिर्याय श्रियं वयोजरितृभ्यो ददाति श्रियं वसानामृतत्वमागन् भवन्ति सत्या समिदामि तत्रौ गङ्गोर्यासिनी बालेया राकाया सरस्वती विद्राणीमक्वभूतगे वरुणानीं स्वस्तगे हृदा किरणमन्यमानो मह्यं मह्यो जो हवीमि जातवेदो विशोऽस्मासु देहि प्रजाभिरग्ने मृतत्वमस्य यस्मै त्वकं सुकृते जातवेदवलोकमग्ने कुणवस्योनम् अश्विनगो सपत्रणं वीरवन्तं गोमन्तकं दहिन्नशते स्वस्ति प्रजां मे गोपाय अमृतत्वाय जीवसे जातान्यरिष्यमाणाञ्चामृते सत्ये प्रतिष्ठिता रामानं पृथिवीं ध्यामनयासकं च शर्माणमदितिकं सुप्रणीतिं दैवेनावकस्वरित्रामनागसहस्रवन्ते मारुहेम स्वस्तगे आयुधाय शतवीर्याय सतोताये अभिमातिशाहे शतन्यारशरदो अतीतानिन्द्रोणे सदति दुरितानि विश्वा दक्षिणावतामिति मानचित्रा दक्षिणावतान्ति विसूर्या दक्षिणावन्तो मृतो भजन्ते दक्षिणावन्त प्रदरतन्नायुः करणे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्र सुष्ठुवागो सस्तनाभिर्विषेम देवहितं यदायुः
శరదాంతి దేవా యత్ర నచక్రాజర సంతనూన పుత్రాసో యత్ర పితరో భవంతి మానామధ్యారే రజదాయుర్గంధోః క్షమైతర్మాతా సా పీతా స పుత్ర విశ్వే దేవాదిపంచజనాథదర్శాతవదర్జనత్వో నక్షత్రం దద్భట్ కుర్వీతోపవ్యుషం నక్షత్రం నైతి యావత్ తత్ర సూర్యో గచ్ఛేత్ తావద్గుర్వేదత్కారే స్యాత్ ఏవ కృతవం భూః పూర్వోక్తస్యాం భగవదాజ్ఞయ భగవత్ప్రీత్యతమఖిలాండకోటి బ్రహ్మాండాయకస్య శ్రేయపదే పురుషోత్తమస్య అస్మిన్ క్షేత్ర నివాసరసకస్య శ్రీ లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం లోక కళ్యాణ క్రియమాన్ లోకక్షేమార్థం సర్వలోకహితార్థం నవాన్నిక ప్రేతర్బ్రహ్మోత్సవే జ్ఞానాజ్ఞానార్థం వా సంభవత్యపి సర్వదోషమనార్థం సంపూర్ణ బ్రహ్మోత్సవ పుణ్యఫలావాప్యర్థం ఏకాన్నిక ప్రయద్ధర పుష్పయాగ మహోత్సవాంగ ఏతదే పుష్పయాగ మహోత్సవాంగ పుతతః పూర్వే వస్తు శుచ్యర్థం సర్వోపగణ శుచ్యర్థం పుష్ప శుచ్యర్థం స్వస్తి పుణ్యాహ వాచనాఖ్యై కర్మకరిష్యమాన పుణ్యాహం భవంతు భ్రవంతు పుణ్యాహం కర్మణోస్తు భవంతు భ్రవంతు పుణ్యాహం కర్మణోస్తు భవంతు భ్రవంతు పుణ్యాహం కర్మణోస్తు వృద్ధశ్రవా సత్యేన పూషా విశ్వవేద స్వస్తిరస్తారక్షారిష్టనేమి స్వస్తి నో బృహస్పతిర్దధాతు పూర్వోక్తస్యాం భగవదాజ్ఞయా భగవత్ప్రీత్యర్థం అఖిలాండకోటి బ్రహ్మాండాయకస్య శ్రేయపదే పురుషోత్తమస్య శ్రీభూసమేత వెంకటేశ్వర స్వామినః ప్రీత్యర్థన్నవాన్నిక ప్రయద్బ్రహ్మోత్సవే సంభవత్యపి జ్ఞానాజ్ఞానార్థం వా సంభవత్యపి సర్వదోష శమనార్థం సంపూర్ణ బ్రహ్మోత్సవ పుణ్యఫలావాప్యర్థం సర్వలోకహితార్థం ఏతత్ పుష్పయాగ మహోత్సవాఖ్యే కర్మ కరిష్యమాణ పుష్పయాగ మహోత్సవాంగ వస్తు శుచ్యర్థం స్థల శుచ్యర్థం ద్రవ్య శుచ్యర్థం పుష్ప శుచ్యర్థం శుద్ధి పుణ్యాహ వాచనాఖ్యే కర్మ కరిష్యమాణ ఓం స్వస్తి భవంతు భ్రవంతు పరమణే స్వస్తి స్వస్తి భవంతు పరమణే స్వస్తి ఓం స్వస్తి భవంతు పరమణే స్వస్తి స్మహ్యై నమసోపసత్య మిత్రదేవ మిత్రధేయన్నాస్తు విషావర్ధయంత సంజీవేమ హరస్య వీరాః త్రేణ వై దేవానాం వృద్ధాని తేన శ్రద్ధాకం శత్రేణ సవనాని ప్రధ్యామేవ తద్వీర్ఘయేష లోకేష ప్రతిష్టతి పూర్వోక్తేతత్కర్మణ వృద్ధిం భవంతు భ్రవంతు కర్మరక్షతాం భవంతు కర్మరక్షతాం భవంతు కర్మరక్షతాం సమృద్ధిః యాం సమృద్ధిః యాపవిష్టానయోపవస్థానవోర్చేత ధాతనా యో విశ్వతమారసస్తస్య వాజగతే హనః తస్మారంగమానవోగస్య క్షయాగజన్మథా దేవాః పవిత్రేణ ఆత్మానం మనతే సదా సహస్రధారే భావమాన్య పునందమా పద్యం పవిత్రం ప్రతీక్షాదశగ్రహ పశవ మాత్యగంతాం ఓర్ధాగాంధయజ్ఞ సంవత్సర ఘగ్నపదరమాత్యగంతాం మనోరణీయాన్ వహతో మహీయానాత్మా గుహాగాన్ నిహితోస్కదంతోః సప్త ప్రాణ ప్రభవందనస్మాత్ సప్తార్జన సమిద సప్త జక్వాః సముద్రాగరయస్య సర్వేస్మాన్ సింధంతే సింధవః సర్వరూపాః బ్రహ్మదేవానాం పదవే కవీనాం సర్వ ప్రాణాం మహేశో మృగాణాం వరుణాగణమః విశ్వక్సేనాగణమః పునఃపాద్యమర్ఘవాచమనో సమర్పయామి శోభనార్థం క్షేమాగ పునరాగమనాగచ్చ ఓం నమో వెంకటేశాయ. శ్రీ వెంకటాచலாதீசம் ஸ்ரீயாத்யாசித வக்ஷசம் ஸ்ரிதச்சேதன மந்தாரம் ஸ்ரீனிவாசம் மகம்பஜே என்று அந்த கல்யாண வெங்கடேஸ்வர சுவாமியை செவித்து கொண்டிருக்கிறோம். இன்று விசேஷமான நன்னாள், அதாவது பங்குனி மாதம் சிரவணா நட்சத்திரம் திருவோண நட்சத்திரத்துடன் கூடிய இந்த நன்னாளிலே
லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வர சுவாமியினுடைய புஷ்ப யாகத்தை முன்னிட்டு சிறப்பு நிகழ்ச்சியை காண இருக்கிறோம். இந்த புஷ்ப யாகத்திலே முதலில் நேற்று அங்குரார்ப்பண கைங்கரியத்தை செய்தார்கள் அர்ச்சக சுவாமி. புற்று மண்ணை கொண்டு வந்து அங்கே பூஜை செய்து அதற்கு அங்குரார்ப்பண கைங்கரியத்தை செய்துவிட்டு இன்று சாஸ்திரோக்தமாக இதோ விஸ்வக்சேன் ஆராதனை சுத்தி புண்ணிய வாஜனத்துடன் ஆரம்பித்த இந்த கைங்கரியமானது பக்தர்களுக்கு அகிலாண்ட கோட்டி பிரம்மாண்ட நாயகஸ்ய ஸ்ரீயஹ பதே புருஷோத்தம அஸ்ய அகணித நேவ திவ்ய அவதாரக அஸ்ய அஸ்மின் க்ஷேத்ர நிவாச ரசிகஸ்ய ஸ்ரீ லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வர சுவாமினஹ பிரீத்யர்த்தம் லோக கல்யாண கிரியமானம் லோக க்ஷேமார்த்தம் நவாஹ்னிக பிரயத்வர பிரம்மோத்சவே ஞான அஜ்ஞானார்த்தம்ப சம்பவத் சர்வதோஷ சமனார்த்தம் சம்பூர்ண பிரம்மோத்சவ புண்ணியஃல அவாப்யர்த்தம் ஏகாஹ்னிக பிரயத்வர புஷ்பயாக மகோத்சவ அக்ஷய கர்மணி சர்வலோக ஹிதார்த்தம் ஏதத் கர்மணி வைகானச திவ்ய பகவத் சாஸ்திரோக்த மார்கேண ஆச்சார்யமுகேன அஹம் காரயிஷ்யே. கோத்ரஸ்ய பரபிரம்ம கோத்ரஸ்ய வீரபிரம்ம ஐஸ்வர்யானாம் அபிவிருத்தியர்த்தம் கோத்ரஸ்ய ஐஸ்வர்யானாம் அபிவிருத்திரஸ்து. யஜமான்யஸ்ய ரேச்சர்ல கோத்ரஸ்ய வாத்தியம் ஓம் நமோ வெங்கடேசாய. இதோ அந்த கோவில் அதிகாரிகளுக்கு சங்கல்ப மந்திரங்களையும் அடுத்து பக்தர்களுக்கு சங்கல்ப மந்திரங்களையும் தொடர்ந்து இப்பொழுது சங்கல்ப மந்திரங்கள் அர்ச்சக சுவாமி கூற இருக்கிறார். இதோ அந்த கைங்கரியத்தை ஆரம்பிக்க உள்ளார். எந்த ஒரு காரியத்தை செய்தாலும் விஸ்வக்சேனருக்கு ஆராதனை சுத்தி புண்ணியாவச்சனத்தை செய்த பிறகுதான் மற்ற கைங்கரியங்கள் செய்வார்கள். ஆகவே பக்தர்களே, இதோ புஷ்பயாகத்தை முன்னிட்டு பகவானை சேவிப்பது என்றால் நவவித பக்திகளாக சேவிக்கலாம். அதிலே இந்த புஷ்பயாகம், அதாவது நவவித பக்திகளை தாண்டி இந்த புஷ்பயாகத்தை செய்ய உள்ளார். எப்படி என்றால், நவவிதம் என்பது சிரவணம், அந்த ஈஸ்வர நாமாவை கேட்பது, கதைகளை கேட்பது. கீர்த்தனம், பகவான் நாமாக்களை பாடி வழிபடுவது. ஸ்மரணம், பகவானை பற்றி அறிவது, நினைவு கூர்ந்து பரவசம் அடைதல். மாதவ சேவா, அதாவது திருவடி சேவை செய்தல். அர்ச்சனை, நாமாவளிகளை சொல்லி பகவானுக்கு அர்ச்சனை செய்தல். வந்தனம், நமஸ்காரங்கள் செய்தல். தாசிய, தாசனாகவே இருந்து பலவிதமாக சேவிப்பது. சாக்கிய, பகவானை தன் உயிர் தோழனாக பாவித்து ஆராதனை செய்வது. ஆத்ம நிவேதனம், தன்னையே பக்தன் பகவானுக்கு பல வழிகளில் அர்ப்பணித்தல்.
அப்படிப்பட்ட பகவானுக்கு இதோ இப்பொழுது சுத்தி புண்ணியாவாஜனத்தை செய்து கொண்டிருக்கிறார். இந்த கைங்கரியத்திலே புஷ்பயாகம் என்றால் இந்த நவவித பக்திகளையும் தாண்டி செய்வது. அதாவது பக்தர்கள் அனைவரும் கூடி அதற்கு பணம் செலுத்தி இந்த புஷ்பயாக கைங்கரியங்களை பகவானுக்கு சமர்ப்பிப்பது. ஆகவே பக்தர்களே, நாமும் நேரடி ஒளிபரப்பில் இந்த புஷ்பயாக சேவையை ஸ்ரீனிவாச மங்காபுரத்திலிருந்து நேரடி ஒளிபரப்பினை செவித்து கொண்டிருக்கிறோம். இந்த புஷ்பயாக நேரடி ஒளிபரப்பின் வர்ணனையாளர் திருமதி அருணா. அந்த புஷ்பங்களுக்கெல்லாம் முதலில் பூஜை செய்து அர்ச்சனை செய்து அதன் பிறகு அந்த புஷ்பங்களை பகவானுக்கும் பத்மாவதி லக்ஷ்மி சமேத கல்யாண வெங்கடேஸ்வர சுவாமியாக எழுந்தருளியிருக்கும் இந்த பகவானுக்கு புஷ்பங்களை இப்பொழுது சமர்ப்பிக்க உள்ளார். ஓம் நமோ வெங்கடேசாய. கோவிந்தா கோவிந்தா. पदे परमे मत्सवत्सा तद्विष्णस्तवते वीर्याय मृगोण भीम कुचरो गिरिष्ठा विक्रमणे स्वदक्षयन्ति भवनानि विश्वा रोमात्रया तनुवा वृधाननते महित्वमन्वस्नुवन्ति उदेते विद्भरतसे पृथिव्या विष्णो देवत्वं परमस्य वित्से चक्रमे पृथिवीमेष एतां क्षेत्राय विष्णुर्मनुषेत सस्यन् अस्य कीरया जरासवरक्षजगो सुजनिमातकारा एव पृथिवीमेष एतां विचक्रमे सतच्च सम्महित्वा विष्णुरस्तवशस्तवेगान्ते शक्रुह्यस्य स्तविरस्य नाम परं विष्णुर्वरेण्यं भर्गो माया च धीमहि तन्नो विष्णुप्रचोदयात् परं विष्णुर्वरेण्यं भर्गो माया च धीमहि तन्नो विष्णुप्रचोदयात् स्वामिनाथस्य मन्त्राद्धा सत्यात् सबलास्तु तत्र भवन्तः श्रीमन्तो महान्तो न गृह्णन्तु तथास्तु एतत् पुष्पादिदेवता उपानान्ते पुष्पादिष्टदेवताभ्यो नमः तलपाद्य अर्घ्य आचमन पुष्पकं दधूपदीप सर्वोपचारान्ते सुप्रसन्न सुप्रीतो वरदो भवन्तो महान्तो न गृह्णन्तु तथास्तु सत्या एता आशिषः सन्तु सकल कल्याण समृद्धिरस्तु वाद्यम् तद्विष्णो परमं पदनो सदा पश्यन्ति सौरगाः तद्विप्राजो विपन्यवोजा कृवागो सस्समिन्दते यत्परमं पदं पर्याप्य अनन्तरायाय सर्वस्तोमोतिरात्रोत्तममहत्भवति सर्वस्याप्ते सर्वस्य दित्ते सर्वमेव तेनाप्नोति सर्वं जयति ஓம் நமோ வெங்கடேசாய. இதோ அந்த லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வரனுடைய வருடாந்திரத்திலே நடைபெற்று கொண்டிருக்கும் புஷ்பயாக சேவையை நேரடி ஒளிபரப்பில் செவித்து கொண்டிருக்கிறோம். ஸ்ரீனிவாச மங்காபுரத்தில் எழுந்தருளியுள்ள இந்த பகவானுக்கு இன்று விசேஷமான புஷ்ப அலங்கார சேவை, அதாவது புஷ்ப யாகத்தை நிர்வகிக்கும் பொருட்டு அர்ச்சக சுவாமி விசேஷமாக பூஜைகள் செய்து கொண்டிருக்கிறார். நேற்று அங்குரார்ப்பணம் முடிந்த கரத்தோடு இன்று காலையிலே இதோ இப்போ இந்த வேளையிலே விஸ்வக்சேன ஆராதனை, சுத்தி புண்ணியாவாஜனம் மற்றும் கலச ஆராதனையை செய்து ஷோடச உபச்சாரங்கள் செய்து அந்த பத்மாவதி லக்ஷ்மி சமேத கல்யாண வெங்கடேஸ்வரருடைய கைங்கரியத்தை அர்ச்சக சுவாமி செய்து கொண்டிருக்கிறார். சிரவண நட்சத்திரம் என்றால் சிரவணத்திலே உதித்தவன், அதாவது திருவேங்கடவன் திருவோணம் என்ற நட்சத்திரத்திலே அவதரித்தவன்.
27 நட்சத்திரங்களிலேயே இரண்டு நட்சத்திரங்களுக்குத்தான் திரு என்ற பெயர் சேர்க்கப்படுகிறது. ஒன்று திருவாதிரை, மற்றொன்று திருவோணம். தெலுங்கிலே சிரவணம் என்று கூறுவார்கள். அப்படிப்பட்ட சிரவணா நட்சத்திரத்திலே அவதரித்தவனுடைய இந்த கல்யாண வெங்கடேஸ்வர சுவாமியினுடைய வருடாந்திர புஷ்பயாகத்தை முன்னிட்டு இப்பொழுது நாம் நேரடி ஒளிபரப்பில் சேவித்து கொண்டிருக்கிறோம். கல்யாண வெங்கடேஸ்வர சுவாமியே கோவிந்தா கோவிந்தா. மங்கள நீராஜனத்தை சமர்ப்பித்து கொண்டிருக்கிறார் அர்ச்சக சுவாமி. ஸ்ரீய காந்தாய கல்யாண நிதையே நிதையேர்த்தினாம் ஸ்ரீவேங்கட நிவாசாய ஸ்ரீனிவாசாய மங்களம் என்று அந்த தங்க ரதத்தை போல் சர்வ பூபால வாகனத்தை போல் அலங்காரம் செய்யப்பட்ட அதிலே லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வரரை எழுந்தருள பண்ணி இந்த புஷ்பயாகத்தை ஆரம்பித்து வைக்கிறார் அர்ச்சக சுவாமி. சேவிக்கலாம். லக்ஷ்மி ரமண கோவிந்தா, பத்மாவதி ரமண கோவிந்தா, ஏடு கொண்டலுவாடா வெங்கடரமணா கோவிந்தா, கல்யாண வெங்கடேஸ்வரனே கோவிந்தா கோவிந்தா என்று அந்த எம்பெருமானை சேவித்துக் கொள்ளலாம். பிரம்மோத்சவங்களிலே பலவித வாகனங்களிலே எழுந்தருளுபவர். அப்படிப்பட்டவர் இதோ இப்பொழுது நமக்கு இங்கே சர்வபூபால வாகனமாக ஏற்பாடு செய்யப்பட்டு அதிலே அந்த லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வரராவை அந்த பகவானை வெங்கடேஸ்வர சுவாமியை எழுந்தருள பண்ணி இதோ இப்பொழுது புஷ்பயாக கைங்கரியத்தை ஆரம்பிக்க உள்ளார். வேத மந்திரங்களை கேட்டு அந்த கைங்கரியங்களை சேவிக்கலாம். ஓம் நமோ நாராயண तृतीयो भ्राता आकृतपुष्टो अस्यात्रा आपश्यं विष्पतिं सप्तपुत्रं सप्तयुञ्जन्ति रथमेकाचक्रमेको अश्वो वहति सप्तनामा तृणाभिचक्रमजरामनर्वं यत्रेमा विश्वा भुवनाधीतस्तुः इमं रथमधिये सप्तदस्तुः सप्तचक्रं सप्तवाहन्त्यश्वाः सप्तस्वसारो अभिसन्नावन्ते यत्र गवान् निहिता सप्तनामा कोदादर्श प्रथमं जायामानमस्तन्वन्तं यदा नस्ता बिभर्ति भूम्या असुरसृगात्मा क्वस्वित् को विद्वां समुपागात् पृष्टो मेतत् पाकः पृच्छामि मनसा वीजानन् देवानामेना निहिता पदानि वत्से बष्कयेधि सप्ततन्तून् विदत्निरेकवयवो तवा ऊम् अचीकित्वाञ्चिकितुषश्चिदत्र कवीन् पृच्छामि विद्मनेन विद्वान् वियस्तस्तम्भशलिमारजां सजस्या रूपे किमपि स्विदेकं यः भ्रावीत्वय ईमङ्गवेदास्य वामस्य निहितं पदं वेः शेष्णः क्षीरं दुःख्रते गावो अस्य वव्रिं वसाना उदकं पदा भूः माता पितरा मृत आभाभाजधीत्यग्रे मनसा संहि जग्मे साभिभत्सुर्गर्भारसा निविद्धा नमस्वन्त युदोपवाकमीयुः युक्ता मातासी धुरि दक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः अमी मेद्वत्सो अनुगामा पश्यत् विश्वरूप्यं त्रिशयो जानेषु तिस्रो मातो स्त्रीन् पितॄन् बिभ्रदेका ऊर्ध्वस्तस्थो नेमवग्लापयन्ति मन्त्रयन्ते दिवो अमुष्या पुष्टे विश्वविदं वाचमविश्वविन्वां द्वादशादन्नहि तज्जरा आयवर्वर्ति चक्रं परिद्यामृतस्य आपुत्रा अग्ने मिथुनासो अत्रा सप्तशतानि विंशतिश्चातस्तुः पञ्चापातं पितरन् द्वादशाकृतिं दिव आहुः परे अर्धे पुरीशिनम् अथे मे अन्य उपारे विचक्षणं सप्तचक्रे शलार आहुरत्पीतं पञ्चारे चक्रे पारिवर्तामाने तस्मिन्नातस्त्वद्भुवानानि विश्वा सा कञ्जानां सप्ततामाहुरेकजं शलिद्यमारुषायो देवजा इति तेषामिष्टानि विहितानि धामशस्तात्रे एजन्ते विकृतानि रूपशः त्रियः सतीस्ताङ्गो मे पुंस आहुः पश्यादक्षन्वान्न विचेददन्दः कविर्यः पुत्रस्य ईमाचीकेतयस्तावीजानात् स पितुष्पिता साधु अवः परेण परयेनावारेण पदावत्सं बिभ्राति गौरदस्तात् सा कद्रीचीकं स्विदर्धं परा आगात् क्वस्वित्सूतेन हि यूते अन्तः अवः परेण पितरं यो अस्यानुवेदा परयेनावारेण कवीयमानः कैः प्रवोचद्देवं मनः कुतो अधिप्रजातं ये अर्वाञ्चस्तां उपरा च आहुर्ये पराञ्चस्तां उ अर्वा च आहुः
इन्द्रश्च या चक्रुतः स्वमतानि धुरानयुक्ता रजासो वहन्ति द्वासु पर्णा सयुजा सखा आयासमानं वृक्षं परीशस्वजाते तयो ओरण्यः पिप्पालं स्वाद्वत्यनश्नन्नन्यो अभिचा आकशीति यत्र आसुपर्णा अमृतस्य भागमनिमेषं विदता अभिस्वरन्ति इनो विश्वस्य भुवानस्य गोपाः समाधिरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वतः सुपर्णानि विशन्ते सुवाते चाधिविश्वे तस्येदा आहुपिप्पालं स्वात्वग्रे तन्नोन्नाशद्यः पितरन्न वेद यद्गायत्रे अधिगायत्रमाहीतं त्रैष्टो भाद्वात्रैष्टो भन्निरतक्षता यद्वा जगज्जगत्याहीतं पदं यत्तद्विदुस्ते आमृतत्वमा आनशुः गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टोभेन वाकं वाकेन वाकं द्विपदा चतुष्पदाक्षरेण मते सप्तवाणीः जगाता सिन्धुं दिव्यस्तभाय तदन्तरे सूर्यं पर्यापश्यत् गायत्रस्या समिधस्तिस्र आहुस्ततो मह्ना प्ररीरिचेम हित्वा उपह्वये सुदुघा अन्धेनुमेतां सहस्तो गोदुगुददो हदेनां श्रेष्ठं सवंसाविता सा आविशन्नोभिद्धो गर्मस्तदुषु प्रवोचं हिङ्कृन्वती वासुपत्नी वसूनां वत्समिच्छन्ति मनसाभ्यागात् रुहामश्विभ्यां पयो अग्नेयं सावर्धतां महते सौभागायां गौरामी मेदनो वत्सं मिषन्तं मूर्धानं हिन्माकुनोन्मातवा श्रुत्वा आनं घर्ममभिवा आवशानामिमा आतिमायुं पयाते पयोभिः अयं शशिन्ते येन गौरभिवृतामिमा आतिमायुं ध्वसनावधिस्थिता सा चित्तिभिर्निः चकारमत्यं विद्युद्भवन्ति प्रतिवव्रिमौ ऊहताम् अनच्छाये तुरगातु जीवमेजद्रवं मध्य आपस्त्यानां जीवो मृतस्याचरति स्वधाभिरमर्त्यो मत्येनाशयोनिः ता अपश्यं गोपामनि पद्यमानमाचपरा आचपतिभिश्चरन्तं ससद्रीचैः सविशोचैर्वसा आन आवारीवर्ति भुवानेष्वन्तः ययीञ्चकारनसो अस्य वेद ययीन्ददर्श हि किन्नु तस्मात् समातुर्यो नापरीवीतो अन्तर्बाहुः प्रजा निरुरोति मा विवेश योर्मे पिता जानितानाभिरत्तबन्धुर्मे माता परोतिवीमहीयम् उत्तानयो शम्भो ओर्यो निरन्तरत्रा पिता दुहितुर्गर्भमादात् पृच्छामि त्वा परमन्तं पृथिव्याः पृच्छामि यत्र भुवानस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः पारमं व्योमाम् इयं वेदिः परो अन्तः पृथिव्यायं यज्ञो भुवानस्य नाभिः अयं सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः पारमं व्योमाम् सप्तार्धा गर्भा भुवानस्य रेतो विष्णो अस्तिष्ठन्ति प्रदिशा विधर्मणि ते धीतिभिर्मना सा देवी पश्चिदः परिभुवः परिभवन्ति विश्वताः न वेदानामि यदि वेदमस्मि निन्यः सन्नद्धो अनासाचरामि यदा मागन्पतमजामृतस्यादिद्वाजो अश्निवे भागमस्याः अपाङ् प्राङ्गे एति स्वधया आगृभीतो मर्त्यो मर्त्ये नाशयोनिः ताशुष्वन्ता विशोचेन आव्यन्तान्या अन्यञ्चिक्किरन्यं ऋचो अक्षरे परमे व्यो मन्यस्मिन् देवा अधिविश्वे निषेदुः यस्तन्न वेद किमृचाकारिष्यति यत्तद्विदुस्त इमे समा आसते सूयवसाद्भगावतीः भूया अथो वयं भगावन्तस्याम अध्यतुनामग्ने विश्वदाने पिबा शुद्धमोदकमाचरन्ति गौरीर्मीमाय सलिलान्तक्षत्येकापदे द्विपदे सा चतुष्पदी अष्टापादे नवापति भभो वृषे सहस्रा अक्षरा परमे व्यो मन् तस्या समुद्रा अधिरिक्षादन्ति तेना जीवन्ति प्रदिशश्चतस्रः तथाक्षरत्यक्षरं तद्दिसमुपाजीवति शकमयं धूममादाधा पश्यं विशुपता अपरयेनावारेण वृक्षानं पुष्णिमपचन्त वीरास्तानि धर्मानि प्रथमान्या आसन् त्रयः केशिना ऋतुता विचक्षरे संवत्सरे वापद एका येषां विश्वमेको अभिचष्टे सजेभिद्राजिरेकस्य ददृशेन रूपं चत्वारि वाक्परिवितापदान्तानि विदुद्ब्राह्मणा ये मानीषिणाः गुहात्रे निहितानेङ्गायन् तुरीयं वाचो मानुष्या आवदन्ति इन्द्रं मित्रं वरुणमग्निमा आहुरतो दिव्यस्सुपन्नो गरुत्मान् एकं सद्विप्रा आबहुता वादन्त्यग्नियमं मा आतरिष्वा आनमाहुः कृष्णन्नियान् हराय सुपर्णा अपोवसा आनादिवमुत्पादन्ति त आवावृत्कन् सदा नाघृतस्यादिघृतेना पृथिवी व्युज्यते द्वादशप्रदयश्चक्रमेकं तेन नभ्या आनिक उतश्चीकेता तस्मिन् साकं त्रिशदानशङ्कवो पिताश्चष्टिर्न चालाचलाशाः यस्ते स्तनश्रयो यो मा यो भूर्येण विश्वापुष्यासि वार्यानि यो रत्नधावासि विद्यत्सुदत्र सदस्वदितमिह दातावेकः यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्या आसन् ते हनाकं महिमानः सृजन्त यत्र पूर्वे साध्याः सन्ति देवाः
समानमेतदोदकमुच्चेत्य वचाहाभिः भूमिं पर्जन्याजिन्वन्ति दिवञ्जिन्वन्त्यग्नयाः दिव्यं सोपन्नं व आयसं बृहन्तामपाङ्गर्भं दरुषरमोषाधीनाम् अभीपतो वृष्टिभिस्तर्पयन्तं सरस्वन्तमवासेजो हवीमि ॐ आनो ओ न आनो ओ भद्रा भद्रा न आनो ओ भद्राः नो भद्रा भद्रा नो ओ नो भद्राः कतावः कतावो भद्रा नो ओ नो भद्राः कतावः भद्राः कतावः कतावो भद्रा भद्राः कतावो यन्तु यन्तुः कतावो भद्रा भद्राः कतावो यन्तु कतावो यन्तु यन्तुः कतावः कतावो यन्तु विश्वतो ओ यन्तुः कतावः कतावो यन्तु विश्वताः यन्तु विश्वतो ओ यन्तु यन्तु विश्वतो दब्धासो विश्वतो ओ यन्तु यन्तु विश्वतो दब्धासः विश्वतो दब्धासो विश्वतो दब्धासो पारीतासो विश्वतो ओ दब्धासो विश्वतो दब्धासो विश्वताः अदब्धासो अदब्धासो पारीतासो दब्धासो पारीतास उद्भितो पारीतासो दब्धासो पारीतास उद्भिताः अपारीतास उद्भितो उद्भित अपारीतासो पारीतास उद्भिताः अपारीतास इत्यपारीतासः उद्भिद इत्युतुभिताः देवानो नो देवा यथा नो देवा नो यथा नो यथा सदं सदं यथा नो यथा सदं सदं यथा सदमिदित् सदं यथा सदमित् सदमिदित् सदमिद् वृधे वृध इत् सदं सदमिद् वृधे इद्वृधे वृध इदित् वृधे इद्वृधे वृध इदित् वृधे सन्न सन् वृध इदित् वृधे सन् वृधे असन्न सन् वृधे असन्न प्रायुवो सन् वृधे सन्न प्रायुवः असन्न प्रायुवो सन्न प्रायुवो रक्षितासो प्रायुवो सन्न प्रायुवो रक्षितासाः अप्रायुवो रक्षितासो प्रायुवो रक्षितासो दिवे रक्षितासो प्रायुवो रक्षितासो दिवे अप्रायुव इत्यप्रायुवः रक्षितासो दिवे रक्षितासो दिवे दिव इति दिवे देवानां भद्रा देवानां भद्रा सोमतिर्भद्रा देवानां भद्रा सोमतिः भद्रा सोमतिर्भद्रा सोमतिर्रोजो यतां सोमतिर्भद्रा सोमतिर्रोजो यतां सोमतिर्रोजो यतां देवानां रोजो यतां सोमतिर्रोजो यतां देवानां सुमतिरिति सुमतिः रुजूयतां देवानां रुजूयतां रोजूयतां देवानां रातिर्देवानां रुजूयतां रोजूयतां देवानां रातिः रुजूयतामित्युरोजूयतां देवानां रातिर्देवानां रातिरभ्या अभिरातिर्देवानां रातिरभ्या अभिरातिरभिनो नोभ्या अभिरातिरभिनाः अभिनो नोभ्या अभिनो निन्या अभिभ्या अभिनोनि नोनि नो निवर्ततां नो निवर्ततां वर्ततामिति वर्ततां देवानां सख्यं देवानां सख्यमुपोपा सख्यं देवानां सख्यमुपासेदिमसेदिमोपा सख्यमुपासेदिमाम् उपासेदिमसेदिमोपोपासेदिमा वयं सेदिमोपोपासेदिमा वयं सेदिमा वयं देवा वयं सेदिम वयं देवाः वयं देवा वयं देवानो देवा वयं देवानाः देवानो देवा न आयुरायुर्नो देवा न आयुः न आयुरायुर्नो न आयुः प्रप्रायुर्नो न आयुः आयुप्रप्रायुरायुः प्रतिरन्तु प्रायुरायुः प्रतिरन्तु प्रतिरन्तु जीवसे तिरन्तु प्रतिरन्तु जीवसे तिरन्तु जीवसे जीवस इति जीवसे तान् पूर्वाया तान् पूर्वाया निविदा पूर्वाया तान् पूर्वाया निविदा पूर्वाया निविदा होमहे निविदा पूर्वाया निविदा होमहे निविदा होमहे वयं होमहे निविदा होमहे
निविदेत् होमहे वयं निविदेति निविदाम होमहे वयं होमहे वयं भगं वयं होमहे वयं भगं वयं भगं मित्रं भगं वयं भगं मित्रं भगं मित्रमदीतिं मित्रं भगं मित्रमदीतिं मित्रमदीतिं दक्षमदीतिं मित्रमदीतिं दक्षम् अदीतिं दक्षमदीतिं दक्षामस्तिधामस्तिदं दक्षमदीतिं दक्षामस्तिधं दक्षामस्तिधं अस्तिधमित्यस्तिधं अर्यमनं वरोणं वरोणमर्यमनामर्यमनं सोमं वरोणमर्यमनामर्यमना वरोणं सोमं वरोणं सोमामश्विना सोम वरोणं सोमामश्विना सोमं सरस्वत्यश्विना सोमं सोमश्विना सरस्वती सरस्वत्यश्विना सरस्वती नो न सरस्वत्यश्विना सरस्वती नः सरस्वती नो न सरस्वती न सुभगा न सरस्वती न सुभगा नो न सुभगा मयो सुभगा नो न सुभगा मयाः सुभगा मयः करन्मयो सुभगा मयस्करत् सुभगेति सुभगा मयस्करन्मयो करदिति करत् तन्नो नस्तत्तन्नो वातो नस्तत्तन्नो वाताः नो वातो नो वातो मयो भुमायो भुवातो नो वातो मयो भूम् वातो मयो भुमायो भुवातो वातो मयो भुवा मयो भुवातो वातो मयो भुवा मयो भुवा मयो भुमायो भुवा भेषजं वा भेषं मयो भुमायो भुवा भेषजं मयोभिधि मयः भू वातो भेषजं भेषजं वा भेषजं तद्भेषजं वा भेषजं तत् भेषजं तद्भेषजं भेषं तन्माता तद्भेषजं भेषं तन्माता तन्माता पृथिवी माता तन्माता पृथिवी माता पृथिवी माता पृथिवी तत्पृथिवी माता पृथिवी तत् पृथिवी पृथिवी तत्पिता तत्पृथिवी तत्पिता पिता तत्पिता द्यौः पिता तत्पिता द्यौः पिता द्यौरिति द्यौः तद्ग्रावा नो ग्रावा नस्तत्तद्ग्रावा न सोमसुतो सोमसुतो ग्रावा नस्तत्तद्ग्रावा न सोमसुताः ग्रावा न सोमसुतो ग्रावा नो ग्रावा न सोमसुतो अमयो भुव सोमसुतो ग्रावा न सोमसुतो अमयो भुवाः सोमसुतो अमयो भुव सोमसुतो अमयो भुवो नमायो भुवो सोमसुतो अमयो भुवो न सोमसुत इति सोमसुताः मयो भुवो नमायो भुवो अमयो भुवो नाश्विना नमायो भुवो अमयो भुवो नाश्विना मयोभ्युति मयः भूम् नाश्विना शृणुतमश्विना नाश्विना अश्विना शृणुतमश्विना शृणुतं दिष्ण्या शृणुतमश्विना शृणुतं दिष्ण्या शृणुतं दिष्ण्या युवं दिष्ण्या शृणुतं दिष्ण्या युवं दिष्ण्या युवमिति युवं तमीशा आनं तमीशा आनं जगातो जगात ईशा आनं तमीशा आनं जगातः ईशा आनं जगातो जगात ईशा आनमीशा आनं जगातस्तस्तुषस्तस्तुषो जगात ईशा आनमीशा आनं जगातस्तस्तुषाः जगातस्तस्तुषस्तस्तुषस्तस्तुषो जगातो जगातस्तस्तुषस्पतिं पतिं तस्तुषो जगातो जगातस्तस्तुषस्पतिं तस्तुषस्पतिं पतिं तस्तुषस्तस्तुषस्पतिं धियं जिन्वं पतिं तस्तुषस्तस्तुषपतिं धियं जिन्वं पतिं धियं जिन्वं धियं जिन्वं पतिं धियं जिन्वं वसे वासे धियं जिन्वं पतिं धियं जिन्वं वासे धियं जिन्वं वसे वासे धियं जिन्वं वासे होमहे वासे धियं जिन्वं वासे होमहे धियं जिन्वमिति धियं जिन्वं हवासे होमहे वसे वासे होमहे वयं होमहे वसे वासे होमहे वयं होमहे वयमिति वयं पूषा नो नः पूषा नो यथा नः पूषा नो यथा नो यथा वेदासां यथा नो यथा वेदासां यथा वेदासां यथा वेदासामसात् अस्वेदासामसदसद्वेदासां सद्वृधे वेदासामसद्वृधे असद्वृधे सदसद्वृधे रक्षिता वृधे सदसद्वृधे रक्षिता वृधे रक्षिता पायुरक्षिता वृधे रक्षिता पायुः रक्षिता पायुरक्षिता पायुरदब्धो दब्धः पायुरक्षिता पायुरदब्धः
पायुरदब्धो दब्धः पायुः पायुरदब्धः स्वस्तये स्वस्तये दब्धः पायुः पायुरदब्धः स्वस्तये अदब्धः स्वस्तये स्वस्तये दब्धो दब्धः स्वस्तये स्वस्तय इति स्वस्तये ॐ भ्यो नमः हरिः ॐ विषेतोर्जे त्वावायवस्था देवो वत्सविता प्रार्पायतश्रेष्ठादमाय कर्माणे आप्यायध्वमग्नया इन्द्राय भागं प्रजावादीरणमीवा आयक्ष्माः मावस्तेन ईशतमाघसग्ंसः ध्रुवा अस्मिन् गोपादोश्चातभक्ष्मीः यजामानस्य पशून्पाहि वसो पवित्रामसि ॐ एतमागन्मदेव यजानं पृथिव्या यत्र देवासो अजोषन्त विश्वे रक्सामाभ्या अगसन्दरं द्वयजुर्भिरायस्पोषे न समिषामाधेम इमा अपश्चमो मे सन्तु देवी रोषाधेत्रायस्वस्वधीते मैनग्गं हिग्गुंसीः आपो अस्मान् मातरः सुन्धयन्तु कृतेन न कृतत्वः पुनन्तु विश्वज्ञं हिरप्रं प्रवहं देवी रुदिदाभ्यः सुचिरा पूतये एमि दीक्षा तपसो स्थनोरासितान् त्वा शिवाग्सग्मा परिदधे भद्रं वर्णं पुष्यन् महीनां पयो शिवच्छोदा शिवच्छो मे देहि रुद्रस्य कनीना काशिचक्षुद्धा आशिचक्षुर्मे देहि चित्पदर्मा पुनातु वाक्पदर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रापोतस्य यत्कामः पुनेतच्छाकेयम् आवो देवास ईमहे वामं प्रयच्छध्वरे आवो देवास आशिषो यज्ञासो हवामहे स्वाहा यज्ञं मनस स्वाहोरोरन्तरिक्षात् स्वाहा जावा पृथिवीभ्यः स्वाहा वादादाराभ्ये आको ओच्चै प्रयुजघ्नये स्वाहा मेधायै मनासेघ्नये स्वाहा आदीक्षायै तपासेघ्नये स्वाहा सरस्वच्चे पूष्णेघ्नये स्वाहा आपो देवे बृहतेर्विश्वसम्भवो जावा पृथिवी उर्वन्तरिक्ष बृहस्पताये हविषा विधेम स्वाहा विश्वो देवस्य नेतुर्मर्तो अवृतचक्षम् विश्वो राय शुद्धति जुम्नुं व्रोणीत पुष्यसे स्वाहा रक्षामयो शिल्पे स्थस्ते वामारभेते मा आपातम् आस्य यज्ञसोदृजाः सर्मा आसि सर्मा मे यच्छ नमस्तेऽस्तु मामा आहिग्गुंसीः ऊर्गश्चाङ्गिरश्चोर्णं मृधामोर्जं मे यच्छ सोमस्य निविरासि विष्णोः सर्मा आसि सर्म यजामानस्य इन्द्रस्य योनिरशिशुरस्याः कृषिस्क्रोध्री उत्स्रायस्व वनस्पत ऊर्ध्वो मा आपाह्यघ्नम् आसः आस्य यज्ञसोदृजाः व्रतं क्रोणतौ व्रतं क्रोणतौ व्रतं क्रोणत अग्निब्रह्माग्निर्यज्ञो वनस्पतिर्यज्ञियाः देवीन्द्रियं मनामहे सुमृळीकामभीष्टाय वर्चोदां विश्वधाय सग्ंसितीर्थानो असद्वसे ये देवा मनो जाता मनोजो दक्षकृतवः तेनो वन्तु तेनः पान्तु तेभ्यः स्वाहा स्वात्राः प्रीता भावत यूयमाप
अस्माकमन्तरुदरे सुषेवाः ता अस्मभ्यमयक्ष्मा आनमीवा अनागसस्वदन्तो देवीरमृता अर्तावृताः यन्ते यज्ञया तनोरपमुञ्चामिनः प्रजाम् अग्निं होमुच स्वाहा आकृता पृथिवीमावीशता पृथिव्या सम्भावा अग्ने त्वग्गं सृजा आगृही वयग्गं सुमन्धिषीमहि रक्षा नो अप्रायच्छन्न प्रमुथेन पुनस्कृधि पुनमनः पुनरायुर्महागात् पुनश्चक्षुः पुनःश्रोत्रं महागात् पुनः प्राणः पुनरात्मा महागाद्वैश्वानरो अदब्धस्तनूप अग्निर्मा पातु दुरिताता वज्जात् त्वमग्ने वृतपा आसि देवा आमच्चेष्वा तं यज्ञेष्वीढ्यः रास्वे यत्सोमा भूयो भरान् देवो नः सवितावसो धातावस्वाधात् एषा ते सक्रतनोरेतद्वच्चस्तया सम्भावभ्राजं गच्छ जोरासि धृता मनासा जुष्टा विष्णवे तस्यास्ते सच्चसा वसप्रसवे तनुयन्त्रमासि यस्वाहा चन्द्रमासि शुक्रमस्य मृतामसि वैश्वदेवमासि चिदासि मनासि धीरासि दक्षिणासि क्षेत्रिया आसि यज्ञियास्य धीतरस्य भयतशीर्ष्णे सा नः सुप्राची सुप्रातीची भव मित्रस्त्वा आपदबद्धेदां पूषाध्वा न स्वाध्रेन्द्राय झक्षाय अनुत्वा माता मञ्जता मनो पिता नुभ्राता सकर्भ्यो नुसखासयोज्झः सा देवी देवमच्चेहीन्द्रियाय सोमं रुद्रस्त्वा वर्तयत स्वस्ति सोमा सखा पुनरेहि व्यस्यस्याधीतिरस्यादिच्चासि रुद्रासि चन्द्रासि बृहस्पतिष्ट्वा सुम्नेरं नादु रुद्रो वसुभिराचाके अधिच्चास्त्वा मूर्धन्नाजि गर्मि देवेजाने पृथिव्याः इलायास्पथमासि घृतवत्स्वाहा अस्मे रामस्मास्मे ते बन्धुः ते रायो अस्मे रायाः मा वयग् राजस्पोषे नव्योष्मतो तो रायाः समक्षे देव्या धिया दक्षिणयोरुचक्षस माम आयुप्रमो शीर्मो अहं तवा वीरान्विदेयतवा देवी संधृषि एष ते गायत्रो भागयति मे सोमा आयभ्रोदाद्वेषते त्रेष्टो भागयति मे सोमा आयभ्रोदात् एष ते जागातो भागयति मे सोमा आयभ्रोदात् छन्दो मानानाघ साम्राज्यङ्गच्छदादिति मे सोमा आयभ्रोदात् अस्माको आसि शुक्रस्ते गृह्यः विचितस्त्वा विचिन्वन्तु अभित्यं देवज्ञं सावितारा मोन्यो कविक्रातुमर्चामि सच्चसा वग्गं रत्नधामभिप्रियं मतिं कविम् ऊर्ध्वायस्यामतिर्भ्य अधिद्युतत्सवीमनिहिरञ्जपानिरममेत सुकृतो कृपा स्वाहा प्रजाभ्यस्त्वा प्रजास्त्वा अनुप्राणन्त प्रजास्त्वामनुप्राणैः चन्द्रं त्वा चन्द्रेण क्रीणामि शुक्रज्ञो शुक्रेणामृतामृतेन सग्मेते गोरस्मेते चन्द्राणि तपशस्तनोरासि प्रजापतेर्वर्णः परमेण पशुना क्रियसे सहस्रपोषं पूषेयम् मित्रो नये सुमित्रध इन्द्रस्योर्मवीश दक्षिणम् उषन्नुषन्दग्स्योनश्चोनं स्वानभ्राजाङ्घा आरे पम्भा आरे हस्तशुहस्ता कृशा नो ये देवस्वमक्रियानास्तान् रक्षध्वं वो दभन्
परिमाग्ने दुश्चारिताद्भादश्च मा सुचारिते भज उदायुषा स्वैषोधस्तामवृताम् अनु प्रतिबन्धा आमबद्महे स्वस्तिगामानेहशम् येन विश्वा परिदृशो वृणक्ति विन्धते वसु आदित्यास्त्वकश्चदित्यै सदा आसीद अस्तभ्राज्यामुरुषभो अन्तरिक्षममीमीतवरिमाणं पृथिव्याः आसीदद्विश्वभुवनानि सम्भ्राट् विश्वेत्तानि वरुणस्य व्रतानि वनेषु व्यन्तरिक्षं तदा नवजमर्वत्सुपया उस्त्रियासु उत्सुकृतं वरुणो विक्ष्वग्निं दिवि सूर्य स्वममुद्रौ सूर्यस्य चक्षुरारो आग्नेरक्षणः कनीनकम् एत्रैतासे भिरीयासे भ्राजमानो विपश्चिता उस्रा एतं धूर्वाह ऊर्जेधा मनस्रौ अवीरहणो ब्रह्मचोधाधौ स्वस्ति जामानस्य गृहान् गच्छतम् भद्रो मेऽसि प्रच्चायस्व भवस्वते विश्वान्यभिधामानि मात्वा अपरिपरिणो विदन्मात्वा अपरिबन्धिनो विदन्मात्वा रुका घायवो विदन् श्रेणो भूत्वा परापतयजामानस्य गृहान् गच्छतन्नौ सख्यस्कृतम् नमो मित्रश्च वरुणस्य चक्षासे महो देवाय तदृतग्ं सापर्यत दूरे दृशे देवजाताय केतवे देवस्पुत्राय सूर्याय सख्यं सता वरुणस्योत्तम्भा नमसि वरुणस्य स्कम्भसज्जानी स्थः वरुणस्यार्थसदन्यस्य वरुणस्यार्थसदा नमसि वरुणस्यार्थसदा नीमासीध याते धामानि हविषा यजन्ति ताते विश्व परिभूरस्तु यज्ञं गयस्प्राणः पतरा न सुवीरो वीरः प्रचार स्वमुदर्यान् अग्नेस्तनोरासि विष्णावे त्वा सोमस्य तनोरासि विष्णावे त्वा अतिथेरातिथ्यमासि विष्णावे त्वा सेनाये त्वा सोमवृते विष्णावे त्वाग्नये त्वा राजस्पोषधे विष्णावे त्वा अग्निस्ते अग्ने जनित्रामसि वृषाणोस्तः उर्वस्यश्चायुरासि पूर्वसि गायत्रेण त्वा छन्दासामन्धामित्रेष्टोभेन त्वा छन्दासामन्धामि जागातेन त्वा छन्दासामन्धामि भवादन्नस्य मनसौ सजे एतसा अरेपसौ मा यज्ञज्ञिष्टं मा यज्ञपातं जातवेदसो शिवो भावतमज्जिनः अग्ना अग्निश्चारति प्रविष्ट ऋषीणां पुत्रो अभिजस्तिपव शनश्चोर्णसूयजा आयजेह देवेभ्यो हव्यज्ञं सतमुप्रायच्छन् स्वाहा आपातये त्वा गृह्णामि परिपतये त्वा गृह्णामि तनूनत्रे साक्पराय सक्मन्नो ज्येष्ठाय अनादृष्टमस्य नादृश्यं देवानामोजः अनाभिजस्त्यभिजस्तिप आनभिजस्तेन्यम् अञ्जसा सच्यमुपागेशज्ञं सुविते माधाः अग्ने व्रतपास्त्वे व्रतपः यातवा तनोर्यज्ञं सामय्या मम तनोरेषा सात्वयि सहनो अव्रतपते व्रताञ्जनो मे दीक्षां दीक्षापातिरमन्यतामनुतपस्तपस्पतिः अग्ं सुरग्ं सुष्टे देव सोमाप्यायतामिन्द्रायै कथनविदे आतुभ्यमिन्द्रप्यायतामात्ममिन्द्रायप्यायस्व आप्याययास्मान् सखीन् संज्ञा मेधया स्वस्तिते देव सोमसुत्यामुदृजामसीय ज्येष्ठाराय प्रेषे भगाय अर्धमृतवादिभ्यो नमो दिवे नमः पृथिव्यै याते अग्ने यस्य या धनुर्वशिष्टाः परेष्ठा वग्रं वच अपावधेत् त्वेषं वच अपावधेत् स्वाहा
या ते अग्नेरजस्य या धनुर्वर्षिष्ठगः परेष्ठ उग्रं वच अपावधे त्वेषं वच अपावधेत् स्वाहा या ते अग्ने हरिसया धनुर्वर्षिष्ठगः परेष्ठ उग्रं वच अपावधे त्वेषं वच अपावधेत् स्वाहा तप्ताया नीमेषि वित्ताया नीमेषि अवातान्मा व्यधितिमवातान्वानाधितं विदेरग्नेर्नभो नामाग्ने अङ्गिर आयु नानां येहि योऽस्यां पृथिव्यामसि यत्तेन अधृष्टं नाम यज्ञयं तेन त्वादाधे विदेरग्नेर्नभो नामाग्ने अङ्गिर आयु नानां येहि यो द्वितीयस्यां पृथिव्यामसि यत्तेन आदृष्टं नाम यज्ञयं तेन त्वाधाधे अनुत्वां देववीतये सिग्युह्यासि सपत्नसाहि देवेभ्यः कल्पस्व सिग्युह्यासि सपत्नसाहि देवेभ्यः शुम्भस्व सिग्युह्यासि सपत्नसाहि देवेभ्यः शुम्भस्व इन्द्रघोषस्त्वावशोभे पुरस्तात् पातु प्रचेतास्त्वा रुद्रे पश्चात्पात् मनो जवास्त्वा पितृभिर्दक्षिणतः पात् विश्वकर्मा त्वादित्ये रुत्तरतृपात् इदमहं तप्तं वार्भा युद्धा यज्ञान् सृजामि सिग्युह्यासि स्वाहा सिग्युह्यश्चादित्यवनि स्वाहा सिग्युह्यासि ब्रह्मवने क्षत्रवनि स्वाहा सिग्युह्यासि सुप्रजावनि रायस्पोषवनि स्वाहा सिग्युह्यस्य वाह देवान् यजमानाय स्वाहा भूतेभ्यस्त्वा ध्रुव असि पृथिवीं दृग्गुंह ध्रुवक्षितश्चन्तरिक्षं दृग्गुंह अच्युतक्षितासि दिवं दृग्गुंह अग्नेर्भस्मा आस्यग्ने पुरे ईशमसि उञ्जते मना उत युञ्जते धियो विप्रस्य बृहतो विपश्चिताः विहोत्रा ददेवयुना विदेकयिन्मही देवस्य सवितुः परिष्टुतिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समोह्लमस्य पाकं सुरे स्वाहा इरावतेध्येनुमतिः भूतग्सूयवसिनी मनाभे दशस्य व्यस्क्यभ्यारोदासि विष्णुये ते दद्धा पृथिवी मभितो मयूखैः स्वाहा देवश्रुतौ देवेष्वाघोषतं प्राची प्रेतामध्वरं कल्पयन्ति ऊर्ध्वं जिज्ञन्नायतं माजिक्वरतं सङ्गोष्ठमावादतं देवी दुर्ये आयुर्मानिर्व आदिष्टं प्रजा मानिर्वादिष्टम् अत्रारमेधा वर्ष्मन् पृथिव्याः विष्णो कर्माणि पश्यदयितो आवृतानि पस्पसे विष्णोर्नकुं वीर्याणि प्रमोयपार्थिवानि विममेरजा गुंसि यो अस्काभायदत्तारज्ञा सदस्तं विचक्रमाणस्तेधोरुघायो विष्णवे त्वा दिवो वा विष्णुत वा पृथिव्यामहो वा विष्णुपुरोरन्तरिक्षात् उबाह्यस्तावशूना पृणस्वा प्रयच्छ दक्षिणाधोत सव्यात् विष्णवे त्वा प्रदद्विष्णस्तवते वीर्येण मृगो न भीमः कुचरोगिरिष्ठाः यश्चोरशत्रुषु विक्रमाणेष्वधिक्षयन्ति भुवनानि विश्वा विष्णो रराढामसि विष्णो स्नप्त्रे स्थो विष्णो शोरसि विष्णो ध्रुवोऽसि वैष्णवमासि विष्णवे त्वा देवश्चित्वा सवितुः प्रसवेऽस्मिनोर्बाहुभ्यां पूष्णोऽस्ताभ्याम् आदाधे नार्यासीदमहगं रक्षासो ग्रीवा अपि गृह्णामि बृहन्नासि बृहद्रवा बृहतीमिन्द्र आयवाचं वद रक्षोहनं वलगहनं वैष्णवीम् इदमहं तं बालगमुद्भापामि यन्नो निष्ट्योऽयममात्यो अनिचखान
इदमहं तं बालकमुद्भावामि यन्नस्य मानो यमसा मानो निचखान इदमहं तं बालकमुद्भावामि यन्नस्य बन्धुर्यमसा बन्धुर्निचखान इदमहं तं बालकमुद्भावामि यन्नस्य जातो यमसा जातो निचखानोत्कृत्यां क्रीडामि स्वरालासि सपत्नः स्वत्रराळस्य भीमाद्यः जनरालासि रक्षोः स्वर्वरालस्य मित्रः रक्षोहनो वलगहनप्रोक्षामि वैष्णवान् रक्षोहनो वलगहनो वानयामि वैष्णवान् रक्षोहनो वलगहनो वस्त्रुणामि वैष्णवान् रक्षोहनो वलगहना उपादधामि वैष्णवी रक्षोहनो वलगहनो पर्यूहामि वैष्णवी वैष्णवमासि वैष्णवस्थ देवस्य त्वासि विदुः प्रासवेस्विनार्बाहुभ्यां पूष्णास्ताभ्याम् आदाधेनार्या सीदमाग्युं रक्षासो ग्रीव अपि गृह्णामि यव आसि यवयास्मद्वेषो यवयाराधीः दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा सुन्धन्तान् लोकाः प्रीतुषधा नमसि उद्धिवग्स्तभानां तरिक्षं प्रणुदृग्गं हस्व पृथिव्यां युतानस्त्वा मारुतो मीनोतु मित्रावरो नो ध्रुवेन धर्मान ब्रह्मवनित्वा क्षत्रवनिराजस्पोषवनि पर्योहामि ब्रह्मा दृग्गोः क्षात्रान् दृग्गाः यदृग्गाः प्रजान् दृग्गुंः ध्रुवासि ध्रुवस्मिन्निजामान आयताने भूयात् घृतेन ज्यावा पृथिवी पूर्वे धामिन्द्रस्य चिदिरासि विश्वजनस्य छाया परित्वा गिर्वनो गिरा इमा भवन्तु विश्वतः वृद्धाय वृद्धायो जुष्टा भवन्तु जुष्टायः इन्द्रस्य सूरसीन्द्रस्य ध्रुवोऽसि ऐन्द्रमासि वैश्वदेवमासि विभूरासि प्रवाहानो वह्निरसि अव्यसो अव्यवाहानः स्वात्रासि प्रचेतास्तुधासि विश्ववेधाः उशिकासि कविरङ्घारिरसि बम्भारिः अवश्चूरासि दवस्वान् चुञ्झूरासि मार्जालीयः अर्थधामासि स्वज्योतिः समुद्रोऽसि विश्वव्याचाः अजोस्य कापादीरसि बुद्ध्रियः सम्भ्रालासि कृशानः परिषज्योऽसि पवामानः नभोऽसि पृथक्त्वा वृष्ट्योऽसि अव्यसूधानः समोह्योऽसि विश्ववेधा ऊनातिरिक्तस्य प्रतिष्ठा अग्नायस्सगरा सगारास्थसगारेण नाम्नारोध्रीनानीकेन पातमा आग्ने पृतमा आग्नयो नमो वस्तु मामा आयुग्गुंसीः ज्योतिरसि विश्वरोपघ्वं विश्वेषां देवानां समितो तग्गुंसो मदनुगृभ्यो द्वेषाभ्यन्यक्रोतेभ्यः उरुयन्तासि वरो ओधघस्वाहा जुषानो अप्तुराज्यस्य वेतु स्वाहा अग्नेनया सुपथा राजे अस्मान् विश्वानि देवविजनानि विद्वान् योच्छस्मज्जोहराणमे नो भूयिष्ठां तेन मा उक्तुं विधेम अयन्नो अग्नेवरे विस्क्नात् त्वयं मूर्धः पुरये एतपरिपिन्धन् अयज्ञं वाजाञ्जयतु वाजा साता अयज्ञं शत्रोञ्जयतु जक्रोश न स्वाहा उरविष्णो विक्रामस्वोरुक्षया जनस्कृति घृतं घ्रोदयोनेऽपि प्रप्रायिग्नपादिन्दिरस्वाहा देवासवितरेशते सोमस्तग्गो रक्षस्वमात्वा आधवन् एतत्तं देव सोमदेवो देवाम् उपाघाः इदमहं मनुष्यान् सह राजस्पोषे न स्वाहा निर्वरो नस्य पाशान्मुच्ये अग्ने व्रतपास्त्वे व्रातपाः यातमा तनोर्यज्ञं सामयि या मम तनोरेषा सात्वयि
यथा जन्मधन्नो आवृतपते व्रताञ्जनो मे दीक्षां दीक्षापातिरमग्रस्तानो तपस्तपस्पतिः उरविक्ष्णो विक्रामस्वो रक्षया आयनस्कृति घृतं घृतयोनेऽपि पुप्रप्रयज्ञपादिन्दिरस्वाहा अत्यन्याम् अगानान्याम् उपागाम् अर्वाक्त्वा परेभ्यः परोवारेभ्यः तन्त्वा आजुषामहे देववनस्पते देवयज्ञायै देवास्त्वा देवयज्ञायै जुषन्तां विष्णवे त्वा ओषाधेत्राय स्वस्वधीते मैनग्गं युग्गुंसीः दिवमाले एखिरन्तरिक्षं मायुग्गुंसीः पृथिव्यां सम्भाव अयुग्गुं हित्वा स्वधेतिस्तेति जानप्रेणाय महते सौभागाय अतस्तं देववनस्पते शतवल्सो विरोह सहस्रवल्सा विवयग्गुरुहेमा क्षत्राय राजन्यो वैश्यं शूद्रं तमसे तस्करं नारकागवीरहणं पाप्मने क्लीबं क्रयाय योगो कामाय भुक्कस्सरो कृष्णाय मागधं गीताय सूतं भक्ताय शैलोषं धर्माय सभाचरं धर्माय रेभं नरिष्ठाय भीमलम् सायकार्यम् आनन्दाय स्त्रीशखं प्रमुदे कुमारी पुत्रं मेधायै रथकारं धैर्याय तक्षाणं श्रमाय कौलालं मायायैकार्मारं रूपाय मणिकारं देवपं शरव्याय इषुकारं धन्वकारं कर्मणेज्याकारं इष्टाय रज्जुसर्गं मृत्यवे मृगयो अन्तकाय श्वनिदं सन्धये जारं देहायोपपतिं विरनत्यै परिवित्तम् आर्त्यै परिविविधानम् आराध्ये निधिशोपतिम् पवित्राय भिषजं प्रज्ञानाय नक्षत्रदर्शम् निष्कृत्यै वेषस्कारी परायोपनाय नूरुधम् नदीभ्यः पौञ्जिष्टम् क्षीगाभ्यो नैषादम् पुरुषं व्याघ्राय दुर्मदम् यद्भ्य उन्मत्तम् गन्धर्वाप्सराभ्यो व्रात्यम् पदेव जनेभ्यो प्रतिपदम् अवेभ्यः किदवम् निर्यताय अगिदवम् पिशाचेभ्यो विदनकारम् तुधानेभ्यः कण्डककारम् उत्सादेभ्यः कुब्जम् देवाभरणम् माभ्यः श्रावम् स्वप्नायान्धम् अधर्माय बधिरम् ज्ञानाय स्मरकारी कामोऽध्यायोपसदम् शिक्षायै प्रश्निनम् उपशिक्षाय अभिप्रश्निनम् मर्यादाहि प्रश्नविभागम् अर्त्यैस्तेन हृदयम् वैरहत्याय पिशुनम् विविद्यै क्षत्तारम् औपद्रष्टाय सङ्ग्रहीतारम् बलायानुचरम् भूम्ने परिष्कन्दम् प्रियाय प्रियवादिनम् अरिष्ट्या अश्वसादम् मेधाय वासः पल्पोली रामाय रजहित्री छायैकार्वाहारम् तथाय आग्नेन्धम् नागस्य पृष्ठायाभिषेक्तारम् रथस्य विष्टपाय पात्रनिर्णेकम् देवलोकाय पेषितारम् मनुष्यलोकाय प्रकथितारम् सर्वेभ्यो लोकेभ्य उपसेक्तारम् भक्तिमधायोपमन्थितारम् सुवर्गाय लोकाय भागदुःखम् वरिष्ठाय नाकाय परिवेष्टारम् अर्मेभ्यो हस्तिपम् जयाश्वपम् पुष्ये गोपालम् तेजसेजपालम् वीर्याय विपालम् विनायिकीनाशम् कीलालाय सुराकारम् भद्राय गृहपम् श्रेयसे वित्तधम् अध्यक्षाय
मन्यवेयस्तापम् क्रोधाय निसरम् शोकायाभिसरम् उत्कूलविकूलाभ्याम् त्रिस्थिनम् योगाय योक्तारम् क्षेमाय विमोक्तारम् वपुषे मानस्कृतम् लीलायाञ्जनीकारम् निरुच्ये कोशकारी यमायासु यम्नयमसो सर्वभ्यो वदोका संवत्सराय पर्यारिणी परिवत्सराय विजाता वत्सराय भस्कद्वरी विद्वत्सरायातीत्वरी वत्सराय विजर्जरा सर्वन्सराय बलिग्नि वनाय वनपम् अन्यदोरण्याय दावपम् शरोभ्यो धैवरम् वेषन्ताभ्यो दाशम् उपस्थावरेभ्यो बैन्दम् नड्वलाभ्यः सौष्कलम् भार्याय कैवर्तम् अवार्याय मार्गारम् तीर्थेभ्य आन्दम् विषमेभ्यो मैनालम् स्वरेभ्यः पर्णगम् गुहाभ्यः किरातम् सानुभ्यो जम्भगम् सर्वदेभ्यः किम् पूरुषम् प्रतिश्रुत्काय रतुलम् घोषाय भषम् अन्ताय बहुवादिनम् अनन्ताय मूकम् महसे वीणावादम् रोषाय तोणभग्नम् आक्रन्दाय दुन्दुभ्याघातम् अवरस्फराय शङ्खध्वम् अर्भुभ्यो निरसन्धाय साध्येभ्यश्चर्मम्णम् भत्सायैवोल्कसम् भूत्यै जागरणम् अभूत्यै स्वपनम् तुलायै वाणिजम् वर्णाय हिरण्यकारम् विश्वेभ्यो देवेभ्यः सिद्मलम् पश्चाद्दोषाय ग्लावम् वृत्यै जनवादिनम् यद्ध्या अपगल्भम् सगुंशराय प्रच्छिदम् हसाय बुद्धुश्चरो मालभते वीणावादङ्गणगङ्गीताय यादशेषा भुल्या धर्माय भद्रवती दोणवत्मम् ग्रामण्यम् वाणिसङ्घातम् नृत्ताय मोदायानुक्रोशकम् आनन्दाय तलवम् अक्षराजाय कितवम् कृताय सभाविनौ त्रेतायादिनमदर्शम् मापराय बहिःसदम् हरये सभास्थानम् निष्कृताय जनकाचार्यम् अध्वने ब्रह्मचारिणम् पिशाचेभ्यः सैरगम् विपासायै गोव्यक्षम् निरृत्यै गोघातम् श्रुते गोविकर्तम् शुद्रष्णाभ्यान्तम् योगाम् विकृन्तन्तम् मागुंसम् भिक्षमाण उपतिष्ठते भूम्यै पीठसर्पिणमालभते अग्नये कुंसलम् वायवे चाण्डालम् अन्तरिक्षाय वगुंशनर्तिनम् दिवे खलदिम् सूर्याय हर्यक्षम् चन्द्रमसे मिर्मिरम् नक्षत्रेभ्यः किलासम् अह्ने शुक्लम् पिङ्गलम् रात्र्यै कृष्णम् पिङ्गाक्षम् भाजे पुरुषमालभते प्राणमपानम् व्यानमुदानकुंसमानन्तान वायवे सूर्याय चक्षुरालभते चन्द्रमसे दिभ्यः श्रोत्रम् प्रजापतये पुरुषम् अथैदानरूपेभ्य आलभते अधिह्रस्वमतिदीर्घम् अधिगृहमत्यगोसलम् अधिशुक्लमतिकृष्णम् अधिश्लक्षमतिलोमशम् अधिकिरीटमतिदन्तुरम् अधिमिर्मिरमतिमेमिषम् आशायै जामिम् प्रतीक्षायै कुमारी ஓம் நமோ வெங்கடேசாய். ஸ்ரீனிவாச மங்காபுரத்திலிருந்து நேரடி ஒளிபரப்பில் புஷ்பயாக கைங்கரியத்தை சேவித்துக் கொண்டிருக்கிறோம். பக்தர்களே, இது வருடத்திற்கு ஒருமுறை நடைபெறும் இந்த கைங்கரியத்தை பக்தர்கள் பணம் கட்டி இந்த சேவையை செய்கிறார்கள். அதாவது பகவானுக்கு நவவித பக்திகள் அல்லாமல் இது ஒரு தனியாக புஷ்பங்களை சமர்ப்பித்து அந்த பகவானிடத்தில் நம்முடைய கைங்கரியங்கள் செய்தால், சரணடைந்தால் அந்த பகவான் நம்மை
அனைத்து விதங்களிலும் ரட்சிப்பார் என்று பொருள். ஆகவே திருமலை அப்பன் இங்கே கல்யாண வெங்கடேஸ்வரனாக, லக்ஷ்மி பத்மாவதி சமேதனாய் இங்கே நமக்கு எழுந்தருள் இருக்கிறார். பர்வதம்
पयाये मेराय ये ना ॐ तन्नो देवीरविष्टयो भवन्तु भीते संयरभिस्रावन्तु नः आयातमित्रारतिभिः कल्पमानं संवेशयन् पृथिवीमुश्रियाभिः तदस्मभ्यं वरुणो वायुरग्निब्रह्त्राष्टं संवेशयन् ददातुः दादावित्रा वरुणा देव अग्नेरिन्द्र तष्ट्वा प्रतिगह्नन्तु मे वचः हुवे देवी मतिथिं जोरपुत्रा तानमध्यमेष्टास्यामहम् इन्द्रेण दत्तं वरुणेन ज्येष्ठमारद्भिरुग्रावहितनागम् एदं मन्द्याभ्या पृथिवी परिददामि समातृशस्यामाकृतः ऊर्जामस्मा ओजसते दत्तं वयो अस्मै वहति दत्तम् ऊर्जामस्मे द्यावा पृथिवी अधा विश्वे देवा मरुत ऊर्जमापः शिवा अस्याहुदयं दर्पयन्तनाभिममोदमनश्चरेह जरा यो जाप्रातमाश्रिया वसप्रातप्रजातनयन्ने दिवष्ट्यः सना मृडादितन्वरुच्कारजन्नय एकमोजस्त्रेधा विचक्रमे अंगे अंगे शोचिषा शिश्रमाणयो अग्राभित्वरुरश्चाग्रभीतः अंगं सामंगं हविषा यजामे हुदे श्रीतमानसा योजजानहम् मञ्जाविशेषक्त्या उतकाशयेनं वरस्परोरा विवसाय अस्यः यो अप्रजावातजायश्च सोऽस्मावनस्पतिं सचतां पर्वतांशः सन्देवरश्मि गात्राय समस्त्वावरायते सन्धे वृष्टिभ्यमर्जेव समसुन्दन्वे ममाम् अरसम्राजम् इषम् अरसंयदुदीजम् अधेदमुद्धराज्यं करम्भेनं विकल्पते करम्भं कृत्वा तेजं यस्पाकम् उदारते हित्वा किल ददुष्टनचक्षुवाचेन रूर्पाः उदे मदं मदमदे सरमीय प्रादयामसे प्रत्वाचरमिव सन्दार्चसस्तावयावचे आविद्यद्यावपृथिवीया विद्यभागवस्विनाः आविद्या ब्रह्मणस्वतिं गुणम्य रसं विषम् अरसं येदिदं विषम् उदेनं दाहमाशिषम् उदेन दद्यात् पुरुषभवादिदः कदः पुनः माभिर्नामरेष्वते वरेत्वा पाविशस्यः रसं विशस्य नायेदमुदन्नफेनामदन्निवाः अभा अज प्रथमा देव विजग दिव्यो गन्धर्वभुवनं सजस्पते रेगा एव नमसा विग्भिद्यः तं द्वाय विब्रह्मणा देवदेव्य नामस्ते अस्तु दिवि ते सदस्तम् दिवे स्पष्ट यततः सर्जत्वागवो यादाहरसौ देवस्यः एका एव नमसा सुसेवमुडा गन्धर्वा भुवनं सजस्पते अनवद्या आभिसमुजग्माभिरप्सराभिरभिगन्धर्वासु समुद्रा संसदनं महाहृता सद्यो आजपराजयन्ते आप्रीयते दन्नक्षत्रिया विश्वाभोजं गन्धर्वं सजद्धे कावस्तदग्रे सा भवर्तत मनासरेदं प्रथमं यदासेत् सकामकामेना बृहदाशय निरय अस्पसं यजमानाय देहे
तं कामं सहसासि प्रतिष्ठित विभुर्विभाव सुसखा सखीयते तम् अग्रं व्रतनासु सासहि सह यजमानाय देहे दुराच्छगमानाय पविप्राणाय खे अस्वन्नासः कामेन मा जनयस्वः कामेन मक्कम आगन्हृदयवृदनम्बरेः यदोऽपि सा मदो मनस्तद्भेत उपमामिह यत्कामकामय मान इदं गुण्मो आसिते हवे तन्वसमो समुद्धता मथितस्य हविषभिः स्वाहा को इदं कस्मा अदत्कामकामयादात् कावद्दातः कामः समुद्रमा विवेशः विश्वे देवास अभिरक्ष्यते रमुदादित्यजागृत एवमस्मिन् मेवं जनाभि उदवाननाभिमेवं प्रावत्परुषय्यावधयः एवो देवाविदरायश्च पुत्रां सचेतस मे शृणुतेदमुक्तम् सर्वेभ्यः वः परिददाम्येदं दायेन दस्तेजरसेन यादः ये देवादिविष्टे पृथिव्या ये अन्तरिक्षे औषधी सप्सुः ते कृणोतेजरसमायुरस्मिता मन्या परिभृक्तमुक्तम् ए सम्प्रयाज उत वानयाज उत भागा औष यश्च देवः येषां प्रजापति स विभक्ता आस्तान्वस्मि सत्सद गृह्णामि दीर्घायित्वाय बृहतेरणाय रिष्यन्त दक्षमाणा सदैवः मणिं विस्कन्दं ददोषणा जङ्घिडा बिभ्रमावयम् जङ्घिडो जम्बदे सराविस्कन्ददोऽभिशोचनात् मणिं सहस्रवेदपरेणं पादविश्वतः अयं विस्कन्दं सहते अयं रक्ष्य प्रबाधते अयं नाविश्वभेषजा जङ्घिडं पादं हसः देवी दत्त्वेन मणिना जङ्घिडेन मयद्भुवा विस्कन्धं सर्वारख्यां शिवयामि सयामहे सणाश्चत्वा जङ्घिडा विस्कन्दादभिषुञ्जताः संवस्यो जतर्यमा संपुषा संबृहस्पतेः समिन्द्रयो धनं जय अपश्यद्वजो इहेव गाव एतनासका एव पुष्यत इहेव तप्रजाधं मयि संज्ञानमस्तु वाः मयांगावकपद्या ससङ्धं मयङ्गोष्ठय अवश्ययते रायस्पर्शेणं बहुला भवन्ति जीवाजिबन्ति रूपवस्सधेमा संवष्टेन सुसदा संरर्या संपुष्ट्याः अहर्जातस्य ये नामतेन वो संसुजामसे संजानान अविहूत यस्मिन् गाष्टे करिष्यणि उभैरामा यदा पराचिरा करन्तां देवीभिरन्यास्त्या सिंहेभ्याघ्र उदय पृथाकैदिशीरग्ने ब्रह्मणे सूर्ययाः इन्द्रयदेवी सुभगापवर्धस्वान एतु अर्चसा संविधानः या हस्तिनी दिविनीया हिरण्यं दिशिङ्ग्रसेयुः पुरुषः सुगासया
इन्द्राय देभिस्वगब्बवर्धः सान एदो अर्चसा संविधानाम् या राजन्यादुन्दुभायायतायन्ति सिंसेनायस्तनयत्नो सुवासया इन्द्राय देभिस्वगब्बवर्धः सान एदो अर्चसा संविधानाम् रथेयखे वृषभश्यवाजे पर्जन्नवादे अरुणशसोऽस्मे इन्द्राय देभिस्वगब्बवर्धः सान एदो वर्चसा संविधानम् यदि गदानं यदि न वाननद्यान् पारेण भवति सखानम् विश्वे देवास अभिरक्ष्यते नमुदा आदित्या जागृत एवमस्मिन् मेवं जनाभि उत वाननाभिमेवं प्रावत्परुषेयावधयः एव देवाविदर यश्च पुत्रा सचेतसो मे शृणुतेदमुक्तुम् ఓం నమో వెంకటేశాయ. ஓம் நமோ வெங்கடேசாய். பக்தர்களே, ஸ்ரீனிவாச மங்காபுரத்திலிருந்து கல்யாண வெங்கடேஸ்வர சுவாமியினுடைய வருடாந்திர புஷ்ப யாகத்தை இவ்வளவு நேரம் சேவித்துக் கொண்டிருக்கிறோம். லக்ஷ்மி பத்மாவதி சமேத கல்யாண வெங்கடேஸ்வர சுவாமியுடைய புஷ்ப யாகத்தை சேவித்துக் கொண்டு இதோ மங்கள நீராஜனத்தை சமர்ப்பிக்க உள்ளார் அர்ச்சக சுவாமி. அனைத்து புஷ்பங்களும் கூட இந்த பகவானுக்கும் தாயார்களுக்கும் சமர்ப்பிக்கப்பட்டது. துளசி, சாமந்தி, செண்பகம் மற்றும் மல்லிகை, கனகாம்பரம் மற்றும் சில புஷ்பங்களால் இந்த பகவானுக்கும் பிராட்டிமார்களுக்கும் அந்த புஷ்பயாகம் சமர்ப்பிக்கப்பட்டது. புஷ்பயாகத்தை நாம் நேரடி ஒளிபரப்பில் இவ்வளவு நேரம் சேவித்தோம். அனைத்து கைங்கரியங்களும் முடிந்து இதோ இப்பொழுது அந்த பகவானுக்காக வாத்தியங்களும் மங்கள வாத்தியங்களும் வாசிக்கப்பட்டு கொண்டிருக்கின்றன. சேவிக்கலாம். அந்த கல்யாண வெங்கடேஸ்வரர் லக்ஷ்மி பத்மாவதி சமேதமனாய் இங்கே எழுந்தருள் இருக்கிறார். இவருடைய இந்த புஷ்ப கைங்கரியத்திலே புஷ்பக விமானம் போல், அதாவது சர்வ பூபால வாகனமாக தயார் செய்து அதிலே இரு பிராட்டிமார்களும் பகவானையும் அதிரோகித்து இந்த புஷ்பயாக கைங்கரியத்தை நடத்தினார்கள். நாமும் சேவித்தோம். பக்தர்களே, பகவானை சேவிக்கலாம், அவனுடைய அனுகிரகத்தை பெறுவோம். ஓம் நமோ வெங்கடேசாய. லக்ஷ்மி ரமண கோவிந்தா, பத்மாவதி ரமண கோவிந்தா, கல்யாண வெங்கடேஸ்வரனே கோவிந்தா கோவிந்தா என்று அந்த ஸ்ரீனிவாச மங்காபுரத்தினுடைய சுற்றுப்புற வளாகத்தையும் கோவிலையும் தரிசனம் செய்து கொண்டிருக்கிறோம். கோபுர தரிசனம் கோடி புண்ணியம் என்பார்கள். ஸ்ரீனிவாச மங்காபுர கோவில் தரிசனத்தை செய்து கொண்டிருக்கிறோம். ஓம் நமோ வெங்கடேசாய. கோவிந்தா கோவிந்தா. இந்த புஷ்பயாகம் கைங்கரியம் தொடர்ந்து பிராட்டிமார்களுக்கும் பகவானுக்கும் மங்கள நீராஜனத்தை சமர்ப்பிக்க உள்ளார் அர்ச்சக சுவாமி. சேஷாச்சலத்திலே யாகம் செய்து கொண்டு, அதாவது அங்கே திருமலையிலே திருமலைப்பனுக்கு யாகம் செய்தார்கள் முனிவர்கள் எல்லாம். இங்கே இந்த கல்யாண வெங்கடேஸ்வரனுக்கு இப்பொழுது புஷ்பயாகம் நடத்தப்பட்டு கொண்டிருக்கிறது. அந்த புஷ்பயாகம் கூட முடியும் தருவாயில் உள்ளது. ஆக ஸ்ரீஹரி இங்கே, அதாவது கல்யாண வெங்கடேஸ்வரர் லக்ஷ்மி பத்மாவதி சமேதராய் பரிவட்ட மேளம். स्वस्ति न ममेतामस्विना भगस्वस्ति देव्यतिरनर्वण स्वस्ति पूषा असुरो दधातु न स्वस्ति द्यावा पृथिवी सुचेतुना
స్వస్థయే వాయముపబ్రవామహే సోమం స్వస్తి భువనస్య యస్పతి బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్య స్వస్థయే దేవా అవంతృభవ స్వస్థయే స్వస్తి మిత్రావరుణ స్వస్తి పద్యే రేవతి స్వస్తి బంధామనుచరేమ సూర్యా చంద్రమసా వివ స్వస్తయనందాక్షమరిష్ఠనేమిం మహద్భూతం వాయసం దేవతానాం అంహోమచమాంగిరసంగయం చ స్వస్త్యాత్రేయం మనసా చతాక్షం శుభగుం శుభం రాష్ట్రం ధారయతాం ధ్రువం ఓం శబ్ద బ్రహ్మకృతాభియోగ విభవ సాక్షాత్ కృతాత్మేశ్వర శ్రీవైఖానస ధర్మశాస్త్ర నిపుణ ఏనైమిశీలయాలయా ఏతత్వ ప్రతిపాదిత కృతదియ శ్రీ విప్రనారాయణ విఖ్యాత పరిషత్సు వేద విదుషాం తేభ్యో నమస్కుర్మహే ఆశీర్వాదమహం కరోతు విదుషాం సబ్రహ్మ ఘోషాహ్వయం సబ్రహ్మ పరిపూర్ణో భవతు తథాస్తు అయం దివ్యాలయః కనకమయ గోపుర ప్రాకార మండపై పరిష్కృతో భవతు అయం దివ్యాలయః కుముదకండ పట్టిక పార ప్రస్తర గ్రీవ క్షుద్రనాసిక మహానాసిక వల్లివేత్రాంబుజ వర్గసింహ కుటుంబస్తూప్యాతో విమానాని హటక రజత హరణ్మణి వజ్ర వైఢూర్య వరమణి ఖచితో భవతు అయం దివ్యాలయః ద్వారపాలక విమానపాలక లోకపాలక ప్రాకారపాలక అనంత గరుడ విశ్వక్సేనాది సర్వ పరివార విగ్రహైః పరిష్కృతో భవతు అయం దివ్యాలయః బాలాలయ మూలాలయ కమలాలయ శాంతాలయ చక్రాలయ యజ్ఞాలయ పచనాలయ క్రీడాలయాద్యనేక ఆలయైః పరిష్కృతో భవతు అయం దివ్యాలయః మత్య కూర్మ వరాహ నారసింహ వామన పరశురామ రాఘవ బలభద్ర కృష్ణ కల్కి ప్రాదుర్భావ దశమూర్తిభిః పరిష్కృతో భవతు అయం దివ్యాలయః కమల విమాన నారికేళ విమాన నంద్యావర్త విమాన సర్వతో భద్ర విమాన కూటాకార విమాన పర్వతాకృతి విమాన చతురస్రాకార విమాన దీర్ఘ చతురస్రాకార విమాన ఆనంద నిలయ విమాన పుణ్యతోటి విమాన దేవకోటి విమానాన్ని ఏకతల ద్వితల త్రితల పంచతల సప్తతల నవతల ఏకాదశతలాద్యైః అనేకతల విమానైః పరిష్కృతో భవతు అయం దివ్యాలయః వృత్తతటాక చతురస్రాకార తటాక దీర్ఘ చతురస్రాకార తటాక పద్మతటాక నీలోత్పల తటాక కల్హార తటాకాత్యనేక తటాకైః పరిష్కృతో భవతు అయం దివ్యాలయః గర్భగృహ మండప అర్ధమండప సోపాన మండప మహామండప ప్రదక్షిణ మండప నృత్య మండప గీత మండప వాద్య మండప పుష్పయాగ మండప మజ్జన మండప మండన మండప వైవాహిక మండప సిద్ధ మండప గ్రీష్మోత్సవ మండప రథ గజ గరుడ తురగ సింహవాహనారోహణ మండప స్ఫటిక మండప వన మండప గిరి మండప చతుస్తంభ మండప షోడశ స్తంభ మండప చతుర్వింశతి స్తంభ మండప ద్వాత్రింశత్ స్తంభ మండప
చతుస్షష్టిస్తంభ మండప శతస్తంభ మండప సహస్రస్తంభ మండప మండపో మండపై పరిష్కృతో భవతు. అయం దివ్యాలయః పంచపాత్ర ఘృతగ్రాహపాత్ర ధూపపాత్ర దీపపాత్ర అర్చనపాత్ర సంధ్యారక్షాదీపపాత్ర గంధపాత్ర పుష్పపాత్ర ముఖవాస నిక్షేపపాత్ర శతధారాపాత్ర సహస్రధారాపాత్ర శంఖనిధి పద్మనీత్యాది భోజనపాత్రైః పరిష్కృతో భవతు. అయం దివ్యాలయః నిత్యోత్సవ నైమిత్తికోత్సవ కామ్యోత్సవ శ్రద్ధోత్సవ శాంత్యోత్సవ పల్లవోత్సవ దవనోత్సవ జలక్రీడోత్సవ సమీప్రహరణోత్సవ పంచపల్లవోత్సవ పంచపర్వోత్సవ భృగుదినోత్సవ నిరాగోత్సవ వసంతోత్సవ అధ్యయనోత్సవ సమీప్రహరణోత్సవ కల్హారోత్సవ భృగుదినోత్సవ మాసోత్సవ పక్షోత్సవ సంవత్సరోత్సవ బ్రహ్మోత్సవైః పరిష్కృతో భవతు. అయం దివ్యాలయః ఏకప్రాకార ద్విప్రాకార త్రిప్రాకార చతుప్రాకార పంచప్రాకార షట్ప్రాకార సప్తప్రాకార రజతమయ స్వర్ణమయ ప్రాకార రజతమయ ప్రాకార తామ్రపట్టసుగరిద ప్రాకార స్వర్ణతోరణాద్యలంకృతో భవతు. అస్మిన్ దివ్యాలయే కృత సాన్నిధ్యస్య అస్య దేవదేవస్య భగవతో నారాయణస్య అర్చ పరవ్యూహ విభవ అంతర్యామి అర్చాభేద వ్యవస్థితస్య దివ్య మహిషీ సమేతస్య అస్మిన్ దివ్యాలయే కృత సాన్నిధ్యస్య అస్య దేవదేవస్య శ్రీ లక్ష్మీ పద్మావతీ సమేత కళ్యాణ వెంకటేశ్వర స్వామినః నిత్యమష్టోత్తర శతరాజోపచార పరిపూర్ణారాధనం భూయాతి భవంతో మహాంతో న గృహ్ణంతు. అస్య దేవదేవస్య శ్రీ లక్ష్మీ పద్మావతీ సమేత కళ్యాణ వెంకటేశ్వర స్వామినః అనుగ్రహేణ సర్వలోకహితార్థం సలోకక్షేమార్థం నవాన్యక బ్రహ్మోత్సవే జ్ఞానాజ్ఞానార్థం వా సంభవత్యపి సర్వదోష శమనార్థం పుష్పయాగ మహోత్సవాంతర్గత మంత్రలోప తంత్రలోప ద్రవ్యలోప కాలలోప శ్రద్ధాలోప సర్వం సాంగం యదా శాస్త్రానుష్ఠితం భూయాతి భవంతో మహాంతో న గృహ్ణంతు. సత్యా ఏతా ఆశిషః సంతు. కళ్యాణ సమృద్ధిరస్తు. పుష్పయాగ మహోత్సవ కాలే దిగ్దేవతానుగ్రహం భూయాతి భవంతో మహాంతో న గృహ్ణంతు. పుష్పయాగ మహోత్సవ కాలే ఆదిత్యాదినవగ్రహనుగ్రహం భూయాతి భవంతో మహాంతో న గృహ్ణంతు. పుష్పయాగ మహోత్సవ కాలే శ్రీభూ సమేత శ్రీ వెంకటేశ్వర స్వామినః అనుగ్రహేణ రాజా రాష్ట్ర గ్రామ యజమాన ఆచార్యార్చక పాచక పరిచారకాది సర్వవర్ణానాం సర్వేషాం భక్తజనానాం చ వ్యాధి చోర భయ దుర్భిక్ష అనావృష్టిరాజబాధాది సర్వ ఉపద్రవ శాంతిర్భవంతో మహాంతో న గృహ్ణంతు. ఏతత్ పుష్పయాగ మహోత్సవ కాలే శ్రీభూ సమేత శ్రీ వెంకటేశ్వర స్వామిన అనుగ్రహం సర్వేషాం భూయాతి భవంతో మహాంతో న గృహ్ణంతు. పుష్పయాగ మహోత్సవ కాలే శ్రీభూ సమేత శ్రీ వెంకటేశ్వర స్వామినః ఆసన పాద్య అర్ఘ్య ఆచమన పుష్ప గంధ ధూప దీప సర్వోపచారాంతే సుప్రసన్న సుప్రీతో వరదో భవంతో మహాంతో న గృహ్ణంతు. సత్యా ఏతా ఆశిషః సంతు. కళ్యాణ సమృద్ధిరస్తు.
దేవదేవోత్తమ దేవతా సార్వభౌమ పురాణ పురుషోత్తమ కిలాండ కోటి బ్రహ్మాండ నాయకస్య विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ